Hari ओम हरि ओम। अग्रे प्रज्वलतं वन्दे जातवेदहुतासनं सुवर्णवनम्लाव्यहं धातारो विश्वतो मुखं। ॐ सुप्रकाश महादीपं सर्वत्र तिमिरापहं सर्वान्तर्ज्योतिं दीपं प्रतिगृह्यतां। हरे ओम। वनस्पतिसद्भूतगन्धारगन्धसुमनहरं आग्रहं सर्वदेवानां धूपयं प्रतिगृह्यतां। हरे ओम। वनस्पतिसद्भूतगन्धारगन्धसुमनहरं आग्रहं सर्वदेवानां धूपयं प्रतिगृह्यतां। हरे ओम। ॐ आपिष्टा मयूर्भवः स्थानचतुधार च महिरणाय चक्षुषे। ॐ अपवित्र पवित्र वा सर्ववस्त्यङ्गत विवाह जस्पुर पुण्डरीकाक्ष सर्वान्तर शुचिः पापहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां पुण्डरीकाक्ष सर्वपापहर हरि सर्वक्लेशहर हरि सर्वदुःखहर हरि। ॐ वटुमन्त्रस्य ब्रह्मा ऋषि दैवी गायत्री छन्दः वटुरूपी ब्रह्मा विष्णु महेश्वर देवता वटुग्रहणे विनियोगः पार्वण पार्वण सर्वहित वटुग्रहणे विनियोगः। ॐ ह्रीं श्रीं वटुकाय नमः। ॐ तमेव ब्रह्मा तमेव विष्णु तमेव परशुतम वटु सर्वात्मने नमः। अत श्रीकृष्णाश्यामं पद्माख्यं पितवासस्यं कदम्बमालिनं कुष्ठं ध्यायतं अस्ति दुर्गति। ॐ तथा हस्तप्रक्षालनं अद्य। ॐ कश्यपक्षेत्रमस्त्य कश्यपक्षेत्रायुषं जमदग्रे त्रायुषं जदेवनात्रायुषं तन्मे अस्तु त्रायुषं। ॐ चन्दनस्य महापुण्यं पवित्रं पावनानं आपदाहरते नित्यं रक्षि वसति सर्वदा। ॐ सुन्दरीव प्रदर्शघांसवाचा प्रमेह पतन्ति जिह्वा घृतस्य धारा आलिख्यनवाची काष्ठानुभिः पुण्यमानः। ॐ पुष्पेषु वसत लक्ष्मी लक्ष्मी वसति पुष्परेः लक्ष्मी च वसति सम्यं सम्यनस्यं तथास्तु मे। हरिः ॐ तथा हस्ते रक्तपुष्पाख्यतं गृहीत्वा हरि ओम तथा विघ्नेश्वराय स्मरेत्। हरि ओम विघ्नेश्वराय नमः। ओम हरि ओम। ॐ खार्वस्तनतनुगचन्द्रवदनं लम्बोदरं सुन्दरं।